ओम चित्याय नमः, ओम सत्यपदाय नमः, ओम नित्याय नमः, ओम उत्तरभाराय नमः, ओम सर्वाग्राय नमः, ओम चांद्रूपिणे नमः, ओम सहस्रिणे नमः, ओम सीधये नमः, ओम सैज्ञाय नमः, ओम सम्मनाय नमः, ओम अमूर्तिये नमः, ओम अनगाय नमः, ओम आदित्याय नमः, ओम अयक्रोधाय नमः, ओम यज्ञाय नमः, ओम अनये नमः, ओम ब्रह्मज्ञे नमः, ओम ब्रह्मज्ञे नमः, ओम सुबलाय नमः, ओम गुणप्रिये नमः, ओम निधिगुणाय नमः, ओम अगाधे नमः, ओम अत्रणमाय नमः, ओम वृद्धाय नमः, ओम दस्वाय नमः, ओम सैन्याय नमः, ओम अंतवार्धाय नमः, ओम भारतदेवे नमः, ओम सायाय नमः, ओम योगिदाय नमः, ओम योगिताय नमः, ओम सर्वगदाय नमः, ओम अनित्याय नमः, ओम सर्वाय नमः, ओम चित्ताय नमः।